तारक हनुमान् स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तं कुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सिद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्वैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्राणां पूजितां प्रणिधानतः। सर्वधामस्तु सन्देहः हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। इति श्री व्यासराज विरचित श्री यन्त्रोद्धारक हनुमान् स्तोत्रं सम्पूर्णम्। हरिः ओम्। ॐ शान्ति शान्ति शान्तिः।